श्रीमते रामानुजाय नमः। श्रीमद्वरवरमुनये नमः। त्रैविध्यविद्धजनमूर्धविभूषणं यत् सम्पत्य सात्विक जनस्य यदेव नित्यं यद्वा शरण्यम् अशरण्य जनस्य पुण्यं तत्संश्रयेम वकुलाभरणाङ्घ्रियुग्मम्। भक्तिप्रभाव भवतद्भुतभावबन्धा सन्धुक्षितप्रणयसाररसौघपूर्णः वेदार्थरत्ननिधिरच्युतदिव्यधामा जीयात्पराङ्कुशपजोधिरसीमभूमा। ऋषिं जुषामहे कृष्ण तृष्णातत्त्वमिवोदितं सहस्रशाखां योद्राक्षीत् द्राविडीं ब्रह्मसंहिताम्। यद्वो सहस्रम् अबहन्ति तमांसि पुंसां नारायणो वसति यत्र सशङ्खचक्रः। यन्मण्डलं श्रुतिगतं प्रणमन्ति विप्राः तस्मै नमो वकुलभूषणभास्कराय। अत्युश्रियः प्रसादेन प्राप्तसर्वज्ञसम्पदं प्रपन्नजनकूटस्थं प्रपद्ये श्रीपराङ्कुशम्। शठकोपमुनिं वन्दे शठानां बुद्धिदूषकम् अज्ञानां ज्ञानजनकं तिन्त्रिणीमूलसंश्रयम्। वकुलाभरणं वन्दे जगदाभरणं मुनिं यश्रुतेरुत्तरं भागं चक्रे द्राविडभाषया। नमज्जनस्य चित्तभिक्तिभक्तिचित्रतूलिका भवाहि वीर्यभञ्जने नरेन्द्रमन्त्रयन्त्रणा। प्रपन्नलोककैरवप्रसन्नचारुचन्द्रिका शठारिहस्तमुद्रिका हठाधुनोतु नेतमः। वकुलालङ्कृतं श्रीमच्छठकोपपदद्वयम् अस्मत्कुलधनं भोग्यम् अस्तु मे मूर्धिभूषणम्। इति श्री पराङ्कुशाष्टकं सम्पूर्णम्।